मवामहे प्रियानन्त्वा प्रियवतिवो मवामहे निलीनन्त्वा निलिवरिवो मवामहे ॐ वसुमः आमजानिर्वदमाद अजासिनिर्वदान्म हरि ओं प्रीत्यते लक्ष्मी च पद्म्याम् अहोरात्रे पार्श्वप्राणिरूपम् ऐश्वनं व्याप्तम् इष्टविमानं मामैवानं सर्वलोकमैवानम् ॐ अम्बे अम्बिके मुबारिके नमानयति कषणं सशतसखाः सुभद्रिकामकामविल्य वासिनीम् ॐ यन्नेन यज्ञमयन्न देवास्तानि धर्माणि प्रथमान्यासन् तेन नाकं महिमाणां रचन्त यत्र पूर्वे स्वाध्याः सन्ति देवाः ॐ राजाधिराजाय नमः नमो वयं वै श्रवणाय कुर्महे सवे कामान् कामकामाय मह्यं कामे शरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं मौर्यं वैराज्यं वैराज्यं पारमेश्वराज्यं महाराज्यमाधिपत्यमयं समन्तपर्यां ये सार्वभौमः सर्वायुषु शान्तारापरागात् विवेकैस्तोलपर्यन्तायाः एकराळिः तदर्थेशश्लोको गीतो मरुता परिवेष्टारो मरुतस्य वसन्धुवे अवीक्षतस्य कामाप्रिये विश्वे देवा सभासदिति ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ नमो दैवे महादैवे शिवायै सततं नमः नमः प्रकृतेवज्राय यदा प्रणता स्मता ॐ मन्त्रपुष्पाञ्जलि समर्पयामिनीं नमस्करोमि यानि तानि निजपापानि च जन्मान्तरकृतानि च तानि तानि सर्वाणि पृच्छन्तु प्रदक्षिणायां कुलदेवते अथ प्रार्थना अन्यतां शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी आवाहनं न जानामि तवार्चनं पूजां दैवं न जानामि क्षम्यता परमेश्वरी गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्ति पुण्यवान् तव दर्शनात् मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं गुरु रूपं देहि जयं देहि यशो